श्रीलक्ष्मीन्द्रसिंहकरुणारसस्तोत्रं श्रीमत्पयोनिधिनिकेतनचक्रपाणि भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगीशशाश्वतशरण्यभवाप्ति पोता लक्ष्मीन्द्रसिंह मम देहि करावलम्बं ब्रह्मेन्द्ररुद्रमरुदर्क किरीटकोटिसङ्घट्टिथाङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहरा च हंस लक्ष्मीन्द्रसिंह मम देहि लम्बम् संसारदावदनाकुलभीकरोरुज्वालाबलीभिरतिदग्धतनूरुहस्यं त्वत्पादपद्मसरसिं शरणागतस्य लक्ष्मीड्रसिंह मम देहि करावलम्ब संसारजालपतितस्य जगन्निवास सर्वेन्द्रियाथ प्रोत्कम्पितप्रचुरतालुकमस्तकस्य रोत्कम्पितप्रचुरतालुकमस्तकस्य मम करावलम्बं लक्ष्मीन्द्रसिंह मम देहे करावलम्भम् संसारकूपमतिगुहोरमखाधमूलं सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य कृपया पदमागतस्य लक्ष्मीन्द्रसिंह मम देहि कराबलम्बम् संसारभिकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषसकलार्थिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मीन्द्रसिंह मम देहि करावलम्बं लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् संसारसर्पविषदिग्धमहोग्रतीव्रदंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाप्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बं संसारवृक्षमघमीजमनं शाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलिनं पततो दयालो लक्ष्मीड्रसिंह मम देहि करावलम्बम् लक्ष्मीण्ड्रसिंह मम देहि करावलम्पं संसारसागरविशालकरालकालनक्रग्रहग्रसितनिग्रहविग्रहस्य

प्रह्लादखेदपरिहारकृतावतार लक्ष्मीन्द्रसिंह मम देहि कराबलम्भं लक्ष्मीन्द्रसिंह मम देहि कराबलम्बम् संसारघोरगहने चरतो मोरारे मारोग्रभेकरमृगप्रचुरार्दितस्य आर्तस्य मत्सरनिदाघसुदुःखितस्य लक्ष्मीन्द्रसिंह मम दे यमभटा कर्षन्ति यत्र भवपाशतर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मीण्ड्रसिंह मम देहि करावलम्बं मम देहि करावलम्बम् लक्ष्मीपते कमलनाभसुरेशविष्णो यज्ञेशयज्ञमधुसूदनविश्वपां ब्रह्मण्यकेशवजनादनवासुदेवालक्ष्मीरसिंह मम देहि करावलम्बम् एकेन च क्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्यतिष्ठन् वामेतरेण वरदा लक्ष्मी नृसिंह मम देहि करावलम्बं लक्ष्मी मम देहि करावलम्बम अंधस्य मेरत विवेक महाधनस्य चोरेर महाबलिभिरिंद्रियनामधेयैः मोहांधकार कुहरे विनिपातितस्य लक्ष्मीं रसिं लक्ष्मी नृसिंह मम देहि करावलम्बं प्रह्लादनारदपराशरपुण्डरेकव्यासादिभागवत पुङ्गभरन्निवास भक्तानुरक्तपरिपालन पारिजात लक्ष्मीन्द्रसिंह मम देहि करावलम्भं लक्ष्मीन्द्रसिंह मम देहि करावलम्भं लक्ष्मीन्द्रसिंहचरणा च स्तोत्रं कृतं शुभकरं भुविशङ्करेण एतत् पणन्ति मनुजा हरिभक्तियुक्ताः तीयां दि तत्पदसरोजमखण्डरूपं तीयां दि तत्पदसरोजमखण्डरूप